इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादोपाध्यायः। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अरब देशस्य आधिकारिक द्विदिवसीय यात्रायां जेद्दाह इति नगरं सम्प्राप्तः। तेनोक्तं यत् भारतदेशः सऊदी अरब इति देशेन सह दैर्घकालिकेभ्यः ऐतिहासिकेभ्यश्च सम्बन्धेभ्यः अत्यधिकं महत्त्वं ददातीति। जम्मूकश्मीरे अज्ञात आततायिभिः अद्य मध्याह्ने अनन्तनाग जनपदस्य पहलगाम इति क्षेत्रे पर्यटकानां समूहैकस्मिन् आक्रमणं कृतम्। प्रधानमन्त्रिणा गृहमन्त्री अपि अस्य स्थलस्य निरीक्षणाय निर्दिष्टः। उपराष्ट्रपतिना जगदीप धनखड़ेन उक्तं यत् संसदाख्यं सदनं सर्वोच्चमस्ति। निर्वाचिताः प्रतिनिधयश्च संविधानस्य विषयवस्तूनां निर्धारणे अन्तिमाः स्वामिनः सन्तीति। अमेरिकादेशस्य उपराष्ट्रपतिना जेसी वेन्स इत्यनेन प्रोक्तं यत् अमेरिका भारतयोर्मध्ये संयुक्ताः वाणिज्यिकगतिविधयः उभयोर्देशयोः सम्बन्धेषु निर्धारितमस्तीति। अपि च आईपीएल क्रिकेट क्रीडा स्पर्धा मालिकायां लखनऊ सुपर जायंट्स इति दलस्य संघर्षात्मकं सामुख्यम् अद्य लखनऊ नगरे दिल्ली कैपिटल्स इति दलेन सह भविष्यति। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अरब देशस्य आधिकारिक द्विदिवसीय यात्रायां जेद्दाह इति नगरं सम्प्राप्तः। तेनोक्तं यत् भारतदेशः सऊदी अरब इति देशेन सह दैर्घकालिकेभ्यः ऐतिहासिकेभ्यश्च सम्बन्धेभ्यः अत्यधिकं महत्त्वं ददातीति। जेद्दाह प्रापणानन्तरं श्री मोदिनः स्वागतं 21 तोपाख्यैः विस्फोटकशस्त्रैः सह जातम्। विशेष सम्मानत्वेन प्रधानमन्त्रिणः वायुयानस्य सऊदी विमानक्षेत्रे प्रवेशानन्तरं तत्रत्यैः सैन्यविमानैः चक्रीय संरक्षायां नीत्वा ससम्मानं विमानस्थाने अवतारितम्। उपक्रमेऽस्मिन् सऊदी वायुसेनायाः F-15 इति विमानानि अनुरक्षायाम् आसन्। श्री मोदी तत्रत्यस्य युवराजस्य प्रधानमन्त्रिणश्च मोहम्मद बिन सलमान इत्यस्य निमन्त्रणे श्री मोदिनः सऊदी अरब राष्ट्रस्य एषा तृतीया यात्रा वर्तते। श्री मोदिना क्षेत्रीय शान्त्याः समृद्धेः सुरक्षायाश्च संवर्धने उभयोः देशयोः संयुक्तहितेषु बलं दत्तम्। एकस्मिन् सामाजिकान्तर्जालीये सन्देशे श्री मोदी उक्तवान् यत् एषा यात्रा भारत सऊदी अरब देशयोः मैत्रीं सुदृढां करिष्यतीति। उपराष्ट्रपतिना जगदीप धनखड़ेन उक्तं यत् संसदाख्यं सदनं सर्वोच्चमस्ति। निर्वाचिताः प्रतिनिधयश्च संविधानस्य विषयवस्तूनां निर्धारणे अन्तिमाः स्वामिनः सन्तीति। अद्य दिल्ली विश्वविद्यालये समायोजिते एकस्मिन् कार्यक्रमे भाषमाणेन उपराष्ट्रपतिना उक्तं यत् संसत् राष्ट्रस्य प्रत्येकं जनवत् सर्वोच्चस्थानं धत्ते। तेनोक्तं यत् संविधाने संसदः उन्नततरं स्थानं कस्यापि प्राधिकारस्य कल्पनापि न कृतास्तीति। Constitution is for the people and its repository of safeguarding it is that of elected representatives. They are the ultimate masters as to what constitutional content will be. There is no visualization in Constitution of any authority above Parliament. Parliament is supreme, and that being the situation, let me tell you, it is as supreme as every individual in the country. उपराष्ट्रपतिना प्रोक्तं यत् भारतीय जनैः आत्मनः अभिव्यक्त्यै स्वेच्छायै आत्मनः अपेक्षाणां प्रतिबिम्बनाय च संविधानान्तर्गतं स्वप्रतिनिधयः चिताः। ते प्रतिनिधयः च निर्वाचनकाले उत्तरदायिनोऽपि भवन्ति। वित्तमन्त्रिणा निर्मला सीतारामनेन प्रोक्तं यत् 47,200 यावत् विकसितराष्ट्रभवनस्य भारतस्य यात्रा न केवलम् एका आकांक्षा वर्तते, अपितु एकं संयुक्तराष्ट्रियाभियानमस्तीति। तया प्रोक्तं यत् विकसितभारताभियानं समावेशयुतं स्थिरं नवाचाराधारितं विकासदृष्टिकोणेन प्रेरितं चास्ति। वित्तमन्त्रिणा अद्य अमेरिकायाः स्टैनफोर्ड इति विश्वविद्यालये प्रदत्त सम्बोधनावधौ उक्तं यत् भारतं विश्वस्य 10म अर्थव्यवस्थायाः 5म अर्थव्यवस्था सञ्जातमस्ति। एतदस्ति भारतस्य वरिवर्धमानया शक्त्या सह वैश्विक प्रासंगिकतायाश्च स्पष्टं संकेतमिति।
If you're looking at a working woman who's pregnant and therefore she needs a maternity leave, till now in India, they were given only 4 weeks of maternity. After delivery, you can take care of your child for 4 weeks and then get back to work, or else obviously you're at a disadvantage. It was Prime Minister Modi's insistence that you should give them 6 months, and that has been executed. संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। अमेरिका देशस्य उपराष्ट्रपतिः JC वेन्स इत्येषः भारतस्य जयपुरनगरस्य यात्रायाम् अस्ति। अवसरेऽस्मिन् तेन वार्ताहरैः सह वार्ताप्रसंगे प्रोक्तं यत् अमेरिका भारतयोर्मध्ये संयुक्ताः वाणिज्यिकगतिविधयः उभयोर्देशयोः सम्बन्धेषु निर्धारितमस्तीति। जम्मूकश्मीरे अज्ञात आततायिभिः अद्य मध्याह्ने अनन्तनाग जनपदस्य पहलगाम इति क्षेत्रे पर्यटकानां समूहैकस्मिन् आक्रमणं कृतम्। व्रणिताः यात्रिणः जनपदचिकित्सालये उपचार्यन्ते। आततायिनश्च सुरक्षाबलेन चक्रीय संरचनापूर्वकम् अन्विष्यमाणाः सन्तीति सूचनास्ति। प्रधानमन्त्री नरेन्द्र मोदी अद्य केन्द्रीय गृहमन्त्रिणा अमित शाहेन सह पहलगाम आतंकी आक्रमणस्य विषये वार्ताम् अकरोत्। तेन अस्याः दुर्घटनायाः विषये श्रीशाहः निर्दिष्टः यत् सः तत्र गच्छेदिति। अस्याः दुर्घटनायाः राज्यपाल मुख्यमन्त्रिभ्याम् अपि निन्दा कृता। जम्मूकश्मीरस्य रामबनेति जनपदे रविवारे मेघस्फोटानन्तरं पुनरुद्धार साहयोगिकानि च कार्याणि युद्धस्तरेण सम्पाद्यन्ते। तत्र 86,400 वितरण ट्रांसफार्मर इत्याख्यानि यन्त्राणि पुनः सक्रियाणि कृतानीति संसूचना वर्तते। केन्द्रीय मन्त्रिणा डॉ जितेन्द्र सिंहेन अद्य प्रोक्तं यत् सर्वाण्यपि विद्युत वितरण यन्त्राणि सद्यः एव सञ्चालितानि स्युरिति प्रयासो विधीयते। तेनोक्तं यत् श्वस्तनं यावत् राष्ट्रिय राजमार्गोऽपि आंशिकरूपेण सक्रियः भविष्यति। मन्त्रिणा प्रशासनस्य प्रशंसां कुर्वता प्रोक्तं यत् तद्धि सर्वातिप्रतिकूलपरिस्थितावपि सर्वश्रेष्ठप्रदर्शनं कुर्वदस्ति। जम्मूकश्मीरस्य मुख्यमन्त्री उमर अब्दुल्ला जलाप्लावस्य स्थितेः निरीक्षणेन सह आपदुद्धारविषये अधिकारिभिः समं चर्चायै तत्र गच्छन्नस्ति। संघ लोकसेवा आयोगेन 24,200 प्राशासनिक सेवा परीक्षायाः अन्तिमपरिणामाः घोषिताः। आयोगेन नियुक्त्यै 9,900 यावत् अभ्यर्थिनाम् अनुशंसा कृता, यस्मिन् 25,700 यावत् पुरुषाः 84,200 महिलाः च सन्ति चिताः। शीर्ष 25 अभ्यर्थिषु 11 महिलाः 14 पुरुषाश्च सन्ति। शीर्ष 5 अभ्यर्थिषु 3 महिलाः 2 पुरुषौ च स्तः। शक्ति दुबे इत्यनया 24,200 वर्षस्य लोकसेवा परीक्षायां प्रथमं स्थानं प्राप्तम्। अवधेयं वर्तते यत् लोकसेवा परीक्षायाः लिखित परीक्षा गतवर्षस्य सितंबर मासे संघ लोकसेवा आयोगेन आयोजिता। तदनन्तरम् अस्मिन् वर्षे जनवरीतः अप्रैल मासं यावत् व्यक्तित्व परीक्षायै साक्षात्काराः च अभवन्। अस्यां प्रतिष्ठित परीक्षायां 4th स्थानं प्राप्तवत्या मार्गी चिराग साह इत्यनया प्रोक्तं यत् सा सन्नद्धतायै प्रायशः 10 होरात्मकमध्ययनं करोति स्म। तया चोक्तं यत् सेवा प्रापणानन्तरं सा महिला सशक्तीकरणाय शिक्षाक्षेत्रे च विशेषकार्यं करिष्यतीति। अन्येन चैकेन सफलार्थिनापि आकाशवाण्या सह संवादो विहितः। केन्द्रीय विद्युदावास नगरीय कार्याणां मन्त्री मनोहर लाल खट्टरः परस्पर हितानां प्रमुख विद्युत क्षेत्रीय परियोजनासु चर्चायै द्वयोः राष्ट्रयोः द्विपक्षीय सहकार्यं सुदृढं कर्तुं च नेपालदेशस्य द्विदिवसीय आधिकारिक यात्रायाम् अस्ति। IPL क्रिकेट क्रीडा स्पर्धामालिकायां लखनऊ सुपर जायंट्स दलस्य संघर्षात्मकं साम्मुख्यम् अद्य सायं 7:30 लखनऊ नगरे दिल्ली कैपिटल्स इति दलेन सह भविष्यति। अवधेयं वर्तते यत् दिल्ली कैपिटल्स दलम् अंकतालिकायां द्वितीये स्थाने अस्ति इति वार्ताः।